कल्याणोत्रो नहायुधः कार्षीवलप्राणेन वृषभेन इदामहे नन्दिकेशरो सम्पूज्य ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः इत्यादामीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्म लोकाः समस्ताः कल्याणोत्रो नहायुधः कार्षीवलप्राणेन वृषभेन इदामहे नन्दिकेशरो सम्पूज्य ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः करविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतमनाय नमो मनोन्मनाय नमः इत्यादामीश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्म लोकाः समस्ताः श्री पार्वती राज्य